ఓం నమః మన తెలుగు స్థుతి కి స్వాగతం ఈరోజు మనం ఆ బ్రహ్మ విష్ణు మహేశ్వరులైన త్రిమూర్తుల స్వరూపమే శ్రీ దత్తాత్రేయ స్వామివారు గురుబలం పొందడానికి దత్తాత్రేయుడు ఎంతో ఉపయోగకరుడు కనుక ఆ దత్తస్తోత్రాన్ని ప్రతిరోజు వినడం వల్ల మీ జాతకంలో ఏదైనా గురుదోషం ఉంటే అది తొలగిపోయి గురుబలం పెరుగుతుంది जटादरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे जगदुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तु ते जराजन्मविनाशाय देहशुद्धिकराय च दिगम्बरादयामूर्ते दत्तात्रेय नमोऽस्तु ते कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नमोऽस्तु ते ह्रस्वदीर्घकृशस्तूला नामगोत्रविवर्जित पञ्चभूतैकदीप्ताय दत्तात्रेय नमोऽस्तु ते यज्ञभोक्त्रे च यज्ञाय यज्ञरूपधराय येग्ना च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु ते आदौ ब्रह्ममद्ये विष्णु ह्यन्ते देव सदा शिवः मूर्तित्रयस्वरूपाय दत्तात्रेय नमोऽस्तु ते भोगालयाय भोगाय योगयोग्याय दारिणी जितेन्द्रियाजितज्ञाय दत्तात्रेय नमोऽस्तु ते दिगम्बराय दिव्याय दिव्यरूपदराय च सदोदितपरब्रह्मा दत्तात्रेय नमोऽस्तु ते जम्बूद्वीपे महाक्षेत्रे मातापुरनिवासिने जयमानसतां देव दत्तात्रेय नमोऽस्तु ते भिक्षाटनं गृहे ग्रामे पात्रं हेममयं करे नानास्वादमयी भिक्ष दत्तात्रेय नमोऽस्तु ते ब्रह्मज्ञानमयी मुद्रा वस्त्रे चाकाशभूतले प्रज्ञानघनबोधाय दत्तात्रेय नमोऽस्तु ते अवधूतसदानन्द परब्रह्मस्वरूपिणे विदेहदेहरूपाय दत्तात्रेय नमोऽस्तु ते सत्यरूप सदाचार सत्याश्रयपरोक्षाय दत्तात्रेय नमोऽस्तु ते शूलहस्तगदापाने वनमालासुकुन्दर यज्ञसूत्रधर ब्रह्मान् दत्तात्रेय नमोऽस्तु ते क्षराक्षरस्वरूपाय परात्परताय च दत्तमुक्तिपरस्तोत्र दत्तात्रेय नमोऽस्तु ते दत्तविद्याढ्यलक्ष्मीश दत्त स्वात्मस्वरूपिणी गुणनिर्गुणरूपाय दत्तात्रेय नमोऽस्तु ते शत्रुनाशकरं स्तोत्रम् ज्ञानविज्ञानदायकम् सर्वपापं शमं याति दत्तात्रेय नमोऽस्तु ते क्षकारकेयप्रसादाच्च नारदेन प्रकीर्ति श्रीनारद नारदेन नारद इति श्री, श्री दत्तात्रेय स्तोत्रम् सम्पूर्णम् मरिनि इला भक्ति वीडियोस् को మన తెలుగు ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి లోకాం సమస్తాం సుఖినో భవంతు సర్వే జనా సుఖినో భవంతు స్వస్తి